ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हन हन दह दह घें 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 वज्रनरसिंहाय आत्मरक्षकाय आत्ममन्त्र आत्मयन्त्र आत्मतन्त्र रक्षणाय ॐ ह्रां वौषट लं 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 श्रीवीरप्रलयकालनृसिंहाय राजभयोर्भयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं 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 श्रीवीरनरसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध आधाररूपाय पातालदिशं बन्ध बन्ध कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध घां घीं घुं घैं घौं घः शाकिनीग्रहं डाकिनीग्रहं ब्रह्मराक्षसग्रहं सर्वग्रहान् बालग्रहं भूतग्रहं प्रेतग्रहं पिशाचग्रहं हिरटोकोयोग्रहं वैरिग्रहं पापग्रहं वध्यवीरवरं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं श्मशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं छेदिग्रहं श्रोत्रग्रहं मूकग्रहं ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहं अग्निदिशयमधिकं ग्रहं सर्वदुष्टग्रहान् नाशय नाशय भूत प्रेत पिशाचान् ग्रहान् नाशय नाशय ब्रह्मराक्षसग्रहान् छेदय छेदय सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्रीनृसिंहाय वीरदेवताय ग्रहं करालग्रहं दुष्टदेवताग्रहं उग्रग्रहं कालभैरवग्रहं। रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहम् इन्द्रादिदेवताग्रहं खण्डय खण्डय। श्रीनरसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशोग्रहान् स्तम्भय स्तम्भय। गदाधर शङ्खचक्रक्षारङ्गधराय आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवताप्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तम्भनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मीनरसिंहाय योगावताराय योगपावनाय परां छेदय छेदय। लं श्रीनरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा। ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हन हन दह दह घें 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 वज्रनरसिंहाय आत्मरक्षकाय आत्ममन्त्र आत्मयन्त्र आत्मतन्त्र रक्षणाय ॐ ह्रां वौषट लं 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 श्रीवीरप्रलयकालनृसिंहाय राजभयोर्भयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं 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 श्रीवीरनरसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध आधाररूपाय पातालदिशं बन्ध बन्ध कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध घां घीं घुं घैं घौं घः शाकिनीग्रहं डाकिनीग्रहं ब्रह्मराक्षसग्रहं सर्वग्रहान् बालग्रहं। भूतग्रहं प्रेतग्रहं पिशाचग्रहं हिरटोकोयोग्रहं वैरिग्रहं पापग्रहं वध्यवीरवरं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं श्मशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं श्रोत्रग्रहं मूकग्रहं ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहं अग्निदिशयमधिकं ग्रहं सर्वदुष्टग्रहान् नाशय नाशय भूत प्रेत पिशाचान् ग्रहान् नाशय नाशय ब्रह्मराक्षसग्रहान् छेदय छेदय सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्रीनृसिंहाय वीरदेवताय। ग्रहं करालग्रहं दुष्टदेवताग्रहं उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहं इन्द्रादिदेवताग्रहं खण्डय खण्डय। श्रीनरसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशोग्रहान् स्तम्भय स्तम्भय। गदाधर शङ्खचक्रक्षारङ्गधराय आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवता प्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तंभनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मी नरसिंहाय योगावताराय योगपावनाय परान् छेदय छेदय। लं श्री नरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा। ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हन हन दह दह घें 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 वज्रनरसिंहाय आत्मरक्षकाय आत्ममंत्र आत्मयंत्र आत्मतंत्र रक्षणाय ॐ ह्रां वौषट लं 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 श्री वीरप्रलयकाल नृसिंहाय राजभयोर्भयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं लं लं। श्रीवीरनरसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध आधाररूपाय पातालदिशं बन्ध बन्ध कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध घां घीं घुं घैं घौं घः शाकिनीगृहं डाकिनीगृहं ब्रह्मराक्षसगृहं सर्वग्रहान् बालग्रहं भूतग्रहं प्रेतग्रहं पिशाचग्रहं हिरटोकोयोग्रहं वैरिग्रहं पापग्रहं वध्यवीरवरं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं श्मशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं छेदिग्रहं श्रोत्रग्रहं मूकग्रहं ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहं अग्निदिशयमधिकं ग्रहं सर्वदुष्टग्रहान् नाशय नाशय भूतप्रेतपिशाचान् ग्रहान् नाशय नाशय ब्रह्मराक्षसग्रहान् छेदय छेदय सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्रीनृसिंहाय वीरदेवताय ग्रहं करालग्रहं दुष्टदेवताग्रहं उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहं इन्द्रादिदेवताग्रहं खण्डय खण्डय श्रीनरसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशो ग्रहान् स्तम्भय स्तम्भय गदाधर शङ्खचक्रक्षारङ्गधराय आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवता प्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तम्भनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मीनरसिंहाय योगावताराय योगपावनाय परां छेदय छेदय लं श्रीनरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा। ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं। ह्रः हन हन दह दह घीं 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 वज्रनृसिंहाय आत्मरक्षकाय आत्ममंत्र आत्मयंत्र आत्मतंत्र रक्षणाय ॐ ह्रां वौषट लं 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 श्री वीरप्रलयकाल नृसिंहाय राजभयोर्भयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं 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 श्रीवीरनृसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध आधाररूपाय पातालदिशं बन्ध बन्ध कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध घां घीं घुं घैं घौं घः शाकिनीग्रहं डाकिनीग्रहं ब्रह्मराक्षसग्रहं सर्वग्रहान् बालग्रहं भूतग्रहं प्रेतग्रहं पिशाचग्रहं हिरटोकोयोग्रहं वैरिग्रहं पापग्रहं वध्यवीरवरं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं श्मशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं छेदिग्रहं श्रोत्रग्रहं मूकग्रहं ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहं अग्निदिशयमधिकं ग्रहं सर्वदुष्टग्रहान् नाशय नाशय भूत प्रेत पिशाचान् ग्रहान् नाशय नाशय ब्रह्मराक्षसग्रहान् छेदय छेदय सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्री नृसिंहाय वीरदेवताय ग्रहं करालग्रहं दुष्टदेवताग्रहं उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहं इन्द्रादिदेवताग्रहं खण्डय खण्डय श्रीनृसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशोग्रहान् स्तम्भय स्तम्भय गदाधर शङ्खचक्रक्षारङ्गधराय। आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवता प्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तंभनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मी नरसिंहाय योगावताराय योगपावनाय परां छेदय छेदय लं श्री नरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा। ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हन हन दह दह घें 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 वज्रनरसिंहाय आत्मरक्षकाय आत्ममन्त्र आत्मयन्त्र आत्मतन्त्र रक्षणाय ॐ ह्रां वौषट लं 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 श्रीवीरप्रलयकाल नृसिंहाय राजभयोर्वयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं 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 श्रीवीरनरसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध आधाररूपाय पातालदिशं बन्ध बन्ध कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध घां घीं घुं घैं घौं घः शाकिनीग्रहं डाकिनीग्रहं ब्रह्मराक्षसग्रहं सर्वग्रहान् बालग्रहं भूतग्रहं प्रेतग्रहं पिशाचग्रहं हिरटोकोयोग्रहं वैरिग्रहं पापग्रहं वध्यवीरवरं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं श्मशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं छेदिग्रहं श्रोत्रग्रहं मूकग्रहं। ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहं अग्निदिशयमधिकं ग्रहं सर्वदुष्टग्रहान् नाशय नाशय। भूत प्रेत पिशाचान् ग्रहान् नाशय नाशय। ब्रह्मराक्षसग्रहान् छेदय छेदय। सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्रीनृसिंहाय वीरदेवताय। ग्रहं करालग्रहं दुष्टदेवताग्रहम् उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहम् इन्द्रादिदेवताग्रहं खण्डय खण्डय। श्रीनरसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशोग्रहान् स्तम्भय स्तम्भय। गदाधर शङ्खचक्रक्षारङ्गधराय आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवता प्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तंभनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मी नरसिंहाय योगावताराय योगपावनाय परान् छेदय छेदय। लं श्री नरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा। ॐ ह्रीं नमो भगवते रौद्ररूपाय पिङ्गललोचनाय वज्रानखाय वज्रदंष्ट्रकरालवदनाय ग्राह्यसाहवनीया दक्षिणान्यन्तककरालवक्त्राय ब्रह्मराक्षससंहारणाय प्रह्लादरक्षकस्तम्भनोद्भवाय ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हन हन दह दह घें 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 वज्रनरसिंहाय आत्मरक्षकाय आत्ममन्त्र आत्मयन्त्र आत्मतन्त्र रक्षणाय ॐ ह्रां वौषट लं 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 श्रीवीरप्रलयकालनृसिंहाय राजभयोर्भयं दुष्टभयं सकलभयम् उच्चाटनाय उच्चाटनाय ॐ क्लां क्लीं क्लुं क्लीं क्लौं क्लः वज्रदंष्ट्राय सर्वशत्रून् ब्रह्मग्रहान् पिशाचग्रहान् शाकिनीग्रहान् डाकिनीग्रहान् मारय मारय कीलय कीलय छेदय छेदय यन्मूलं चूर्णय चूर्णय लपमलं चूर्णय चूर्णय शवमलं चूर्णय सर्वमलं चूर्णय हवमलं चूर्णय ॐ क्लां क्लीं क्लौं क्लैं क्लौं क्लः लं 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 श्रीवीरनरसिंहाय इन्द्रादिशं बन्ध बन्ध वज्रनखाय अग्निदिशं बन्ध बन्ध ज्वालावक्त्राय यमदिशं बन्ध बन्ध करालदंष्ट्राय नैऋत्यादिशं बन्ध बन्ध पिङ्गलाक्षाय वरुणदिशं बन्ध बन्ध ऊर्ध्वनखाय वायव्यदिशं बन्ध बन्ध नीलकण्ठाय कुबेरदिशं बन्ध बन्ध। ज्वालोत्केशाय ईशानो दिशं बन्ध बन्ध। ऊर्ध्वबाहवे ऊर्ध्वदिशं बन्ध बन्ध। आधाररूपाय पातालदिशं बन्ध बन्ध। कनकश्यपसंहारणाय आकाशदिशं बन्ध बन्ध। उग्रदेहाय अन्तरिक्षदिशं बन्ध बन्ध। भक्तजनपालकाय स्तम्भोद्भावाय सर्वदिश बन्ध बन्ध। घां घीं घुं घैं घौं घः। शाकिनीगृहं डाकिनीगृहं ब्रह्मराक्षसगृहं सर्वग्रहान् बालगृहं भूतगृहं प्रेतगृहं पिशाचगृहं हिरटोकोयोगृहं वैरिगृहं पापगृहं वध्यवीरवरं कूष्माण्डगृहं मलभक्षकगृहं रक्तदुर्गगृहं श्मशानदुर्गगृहं कामिनीगृहं मोहिनीगृहं छेदिगृहं छेदिगृहं श्रोत्रगृहं मूकगृहं ज्वरगृहं सर्वगृहं ईश्वरदेवतागृहं कालभैरवगृहं वीरभद्रगृहं अग्निदिशयमधिकं गृहं सर्वदुष्टग्रहान् नाशय नाशय। भूतप्रेतपिशाचान् ग्रहान् नाशय नाशय। ब्रह्मराक्षसग्रहान् छेदय छेदय। सर्वग्रहान् निर्मूलय निर्मूलय। ॐ नमो भगवते श्रीनृसिंहाय वीरदेवताय। ग्रहं करालग्रहं दुष्टदेवताग्रहं उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्खिनीग्रहं महाबाहुग्रहं इन्द्रादिदेवताग्रहं खण्डय खण्डय। श्रीनृसिंहकरालदंष्ट्राय किन्नरकिं पुरुषगरुडगन्धर्वसिद्धविद्यान्धराय दिशो ग्रहान् स्तम्भय स्तम्भय। गदाधर शङ्खचक्रक्षारङ्गधराय आत्मसंरक्षणाय छेदीन् अनन्तकण्ठ हिरण्यकश्यपु संहारणाय प्रह्लादवरप्रदाय देवता प्रतिपालकाय रुद्रासखाय रुद्रमुखाय स्तम्भनोद्भवाय नारसिंहाय ज्वालादाहकालाय महाबलाय श्रीलक्ष्मीनरसिंहाय योगावताराय योगपावनाय परान् छेदय छेदय। लं श्रीनरसिंहाय घें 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 कुरु कुरु क्षं क्षं मां रक्ष हुं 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 फट् स्वाहा।